नमस्ते वार्ता संस्कृतं प्रति स्वागतम्। इयमत्र अश्वती आदौ प्रमुखाः वार्ताः। राष्ट्रस्य नारीशक्तिनिमित्तम् आदरं समर्प्य प्रधानमन्त्री भारतस्य नारीशक्तिं प्रति आसीत् पाकिस्तानस्य पन्द्वाह्वानं। सिन्दूरं भारतस्य धीरतायाः प्रतीकं। केन्द्ररक्षणे मध्यप्रदेशाय विकासः। भोपाले प्रधानमन्त्रिणः मेगा रोड शो। पाक् गुप्तविभागात् आगता महिला केरलस्य मनोरञ्जकपर्यटनविभागस्य प्रचारका वा। व्लोगर् रूपेण केरलमागतवत्याः विषये परिशोधनायां केन्द्रपरिशोधना विभागः ज्योति मल्होत्रा पय्यन्नूरं सन्दृष्टवती। काशीपुरं वनशास्ता क्षेत्रोत्सवचित्राणि दृश्यचित्राणि च तस्याः सामाजिकमाध्यमे। भारताय नयतन्त्र जयप्रापणं। पाकिस्तानोपरि सहताप परामृशतां परित्यज्य कोलम्बिया। पाकिस्ताने मृतभटेभ्यः दर्शित दुःखसूचना अपराधकरमासीत् इति कोलम्बिया राष्ट्रस्य वैदेशिककार्यमन्त्रालयम्। अधिकृतानां मतपरिवर्तनं भारतप्रतिनिधिसङ्घानां प्रतिषेधात् परम्। दशमवार्षिके जनमाध्यमः दशाब्दपरिधौ जनं मनसि जनं दर्शयित्वा माध्यमपरिवारः राष्ट्रीयतां लक्ष्यं कृत्वा साभिमानं समग्रे। प्रेक्षकेभ्यः हृदयात् नन्दि। वार्ताः विस्तरेण। पाक् गुप्तविभागात् आगता महिला केरलस्य मनोरञ्जकपर्यटनविभागस्य प्रचारका वा। व्लोगर् रूपेण केरलमागतवत्याः विषये परिशोधनायां केन्द्रपरिशोधना विभागः 7 दिनदर्शनकाले ज्योति मल्होत्रा पय्यन्नूरमपि सन्दृष्टवती। परिशोधनायां केन्द्रगुप्तदलविभागः विशदांशान् प्रति। भारतीय समुद्रतटसेनायाः सुप्रधान परिशीलनकेन्द्रं भवति एळिमला नाविका अकादमी। न केवलमेतत् CRPF इत्यस्य तथा विविधसेनाविभागानां परिशीलनकेन्द्रं कण्णूरे वर्तते। एतस्मिन् स्थाने एव गुप्तविषये न्यायविचारणायां पतिता ज्योति मल्होत्रा नियन्त्रणं विना आगत्य गतवती। ज्योति मल्होत्रायाः सामाजिकपुटानि एव घटना इयं साक्ष्यं वहति। केरलस्य मनोरञ्जकपर्यटकविकासाय एव प्रमुखतां दत्त्वा ज्योत्याः वीडियो चित्राणां प्रारम्भणं चलति यूट्यूब् मध्ये। गत जनवरी मासे केरलमागत्य 7 दिनपरिधौ एषा सन्दर्शनम् अकरोत्। घटनायां केन्द्रगुप्तदलं परिशोधना प्रारब्धा। यात्रासम्बन्धी पूर्णकार्यम् अन्वेष्टुं तथा यात्रायाः पृष्ठौ इतरलक्ष्यम् आसीत् वा इत्यपि अन्वेष्टुं निर्धारयति गुप्तदलविभागः। वार्तादलं जनम्। राष्ट्रस्य नारीशक्तिनिमित्तम् आदरं समर्प्य प्रधानमन्त्री भारतस्य नारीशक्तिं प्रति आसीत् पाकिस्तानस्य पन्द्वाह्वानं। सिन्दूरं भारतस्य धीरतायाः प्रतीकं भवति। तस्य प्रत्युत्तरं तेभ्यः प्राप्तमिति प्रधानमन्त्री अवोचत्। लोकमतराणी अहल्याभाई होळ्करस्य 300तम जन्मदिनं भवति अद्य। राष्ट्रं कार्यक्रमं विपुलरीत्या आचरति। माल्वा राजवंशस्य राणी अहल्याभाई होळ्कर् भारतस्य स्त्रीशक्तीकरणस्य मातृका आसीत्। औरङ्गजेबस्य नेतृत्वे नाशित काशी विश्वनाथमन्दिरं परिवर्तनं कृत्वा पुनः स्थापिता महिला आसीत् एषा महाभागा। अयोध्या श्रीराममन्दिरं मधुरा श्रीकृष्णमन्दिरं पुनः प्राप्तुं तस्याः यत्नः अविस्मरणीयं भवति। 25-17-तमकाले महाराष्ट्रायाः बीड् जनपदस्थ चुण्डिग्रामे आसीत् अहल्यायाः जन्म। सामान्यपरिवारे जन्मं प्राप्य माल्वा केन्द्रं कृत्वा इण्डोर् मध्ये आसीत् तस्याः प्रशासनं। होळ्कर् राजवंशस्य राणी सद्भरणस्य मातृका भारताय समर्पिता धीरा महिला आसीत्।
വാർഡ് വിഭജനസ്യ ന്യൂനതാം പരിവൃത്യ നൂതനവിജ്ഞാപനം ബഹിർപ്രേഷ്യ കേരളസ്ഥപ്രശാസനവിഭാഗः एकस्मिन् स्थाने एव एकात् अधिकाः वार्डगणाः समायोज्य आसीत्। पूर्वं केरळसर्वकारस्य विज्ञापनं तदेव परिवर्तितं भवति। जनमाध्यमस्य सूचनायाः पश्चात् आसीत् परिवर्तनम्। पहलगाम भीकराक्रमणे विद्वेषणप्रचरणद्वारा भारतं परिहसित पूर्व पाकिस्तान क्रिकेटर शाहिद अफ्रीदेः कृते तथा उमर गुल्ला इत्यस्मै च दुबाई मध्ये स्वागतसत्कारं समायोज्य मलयाळी संस्था कुसट बीटेक अलुमिनी असोसिएशन द्वारा आसीत् कार्यक्रमः। ओर्मचुवडुकल इति कार्यक्रमे अतिथिद्वयमासीत् ते विशदांशान् प्रति। पहलगाम भीकराक्रमणात् परं भारतीयाः एकमनसा वर्तते इत्यस्मिन् साहचर्ये भवति अपमानयुक्तम् इदं सम्भवम्। दुबाई देशे कोचिन् सर्वकलाशालायाः बीटेक अलुमिनी असोसिएशन विभागेन आयोजिते कार्यक्रमे नृत्यमत्सरकार्यक्रमः भारतस्य उपरि तद्वत् भारतसैन्यस्य उपरि परिहासं कृतवन्तौ शाहिद अफ्री तद्वत् उमर गुल इत्येतयोः पाकिस्तान जनयोः स्वीकरणं कृत्वा केरळीयाः। मे मासस्य 25 दिनाङ्के दुबाई ऊद्मेता स्थाने पाकिस्तान असोसिएशन प्राङ्गणे आसीत् अयं कार्यक्रमः। पाकिस्तान असोसिएशन ऑफ दुबाई इति संघटनायाः आयोजितकार्यक्रमे भागं स्वीकर्तुम् आगतवन्तौ एतौ नृत्यमत्सरवेदीं प्रति क्षणं कृत्वा केरळीयाः। संघटनायाः सांस्कारिककार्यक्रमं स्थगनं कृत्वा शाहिद अफ्रीने उमर गुल इत्येतयोः स्वीकरणं कृत्वा संघाटकाः दायित्ववन्तः वेदिकां प्रति एतयोः क्षणं कृत्वा आनीतवन्तः। एतस्य चलनचित्रदृश्यानि समूहमाध्यमेषु प्रचुरप्रचारं प्राप्नोत्। वेद्यां प्राप्तवन्तः क्रिकेट् क्रीडकम् अस्य उपरि सद्भाषणं कृतवन्तौ आस्ताम्। केरळीयकलालयानां UAE देशस्थ पूर्वविद्यार्थिनां संघटना भवति अकाफ असोसिएशन अस्य कार्यदर्शी दीपु AS कोचिन् यूनिवर्सिटी बीटेक अलुमिनी असोसिएशन इत्यस्य दायित्ववाहकः अपि स्वीकरणावसरे भागं स्वीकृतवन्तः आसन्। विषयमिदं विवादे साहचर्ये विशदीकरणपत्रिकां प्रसिद्धीकृत्य संघटना पहलगाम भीकराक्रमणात् पूर्वम् एव निश्चितवेदीं भवति पाकिस्तान असोसिएशन हाल् तद्वत् शाहिद अफ्री उमर गुल च क्षणं विना स्थानम् आगतवन्तः इत्यादि असत्ययुक्तं भागं पत्रिकायामस्ति। शाहिद अफ्रीनः यूट्यूब् चैनल भारते निरोधितमस्ति इत्यस्मिन् साहचर्ये किमर्थम् अफ्रीने स्वीकरणं कृतम् इति विमर्शः आगतः अस्ति। अनेन साकं संघटनायाः राष्ट्रियपश्चात्तलं परिशोधनं करणीयम् इत्यपि अभिप्रायः समूहमाध्यमेषु आगच्छन्ति। वार्तादलं जनम्। वार्ता संस्कृतम् अत्र सम्पद्यते। अग्रिमवार्ता संस्कृतं परश्वः सायं 5:05 अधिकवार्तानां दृश्यानां कृते जनम् tv.com सन्दृश्यतां। शुभं भूयात्।